सहस्रकोटिसदृशं ज्योतिर्मयं मङ्गलं तप्तकाञ्चनसन्निभं अगणितगुणैपूर्णं च चिद्रूपिणं ब्रह्मा विष्णु महेश देवमुनिदिक्पालादिभिः सेवितं भगवन्तं पुरुषोत्तमं च परमात्मानन्दसच्चिन्मयम् भूवासं करुणानिधिं नरत्वं धृत्वा महाकरुणया लोकोद्धारणकार्यहेतुजनितं श्रीसत्यलोकाधिपं वैदर्भी निजगर्भपावनकृतं श्रीवरदराजात्मजं जीवाश्रमपतिं शङ्करप्रियसखं पद्मावतीनायकम् नानावर्णसुवस्त्रशोभिततनुं श्रीभगवती वल्लभं भगवती दक्षिणसंस्थितं शिवमयं नानाद्भुतैर्हर्षदम् कारुण्यामृतपूर्णवक्त्रजलजं मन्दस्मितं सुन्दरं पङ्केरुहसमकोमलाङ्घ्रियुगलं भगवत्पदं चिन्तये भूमिर्जलवायुरग्निरधिपं चन्द्रार्कनेत्रं प्रभुं श्रीमूर्तिस्थितं वाञ्छितार्थवरदं लीलाविनोदप्रियं जीवन्मुक्तिप्रदं च मोक्षवरदम् आनन्दसन्दायिनं वन्देऽहं कलिकल्मषघ्ननियतं दीक्षाप्रदं चिन्मयम् भक्त्या पूरितभक्तहृन्निवसितं भक्तिप्रियं भक्तिदं साक्षात्कारमहाप्रसादवरदम् एकत्वबोधप्रदम् आत्मज्ञानकरं परात्परतरं चानात्ममायाहरं तं शरणागतवत्सलं प्रणमत भगवन्तमेवाश्रये महिमा परश्चानन्तविक्रमः अनन्तसौख्यप्रदोऽनन्त मोक्षदो कल्मषस्तथा अतुलो अमृतश्चैव अचञ्चलो मनोद्भुतः अन्तर्ज्योतिश्चान्तरात्मा पूर्णान्तर्बहिस्थितः अन्तर्निष्ठो अशेषश्च अखिलात्माखिलप्राणधृत् अप्रमत्तो अघोरश्च अलङ्कारप्रियस्तथा अनन्तकल्याणगुणवान् अखण्डज्योतिस्वरूपभाक् अभीष्टानन्तफलदो अमृतभाषीयनाहतः अनन्तकरुणामूर्तिर्यो अहेतुककृपानिधिः अजस्वरूपश्चाविनाशी अमितवीर्योऽतिपराक्रमः अपूर्वसत्यनिष्ठश्च अनन्तगुणसागरः अनगश्चार्तिहन्तायो अखिलाभयस्तथा अखिलेश्वरो अकामश्च अशक्तिहन्तातिसुन्दरः अक्षररूप्य च न प्रीतो अशेषार्तिप्रणाशनः अमृतोऽमितप्रभावो अवतारोऽध्यात्मज्ञानदः
बुद्धिस्वरूपधृत् श्रीभगवान् नमः श्रीभगवान् नमः श्रीभगवान् नमः श्रीभगवान् नमः अव्याजकरुणामूर्तिर्यो आपद्व्याधिहरस्तथा अनन्तानन्तसुखदो अप्रमेयो अव्ययस्तथा अग्रगण्यो अचिन्त्यश्च अग्रपूज्यो गणाशकः अवस्थात्रयविनिर्मुक्तो अन्तर्याम्यति मेधजः अनाथनाथो धर्मज्ञो अव्यक्तोमितविक्रमः आद्यन्तरहितश्चात्मा जितश्चामरपूजितः अगणास्य भयातीतो अशोकश्चादिवन्दितः अपराजितश्चात्मरूपो अभयहस्तप्रदर्शकः आश्रितेष्टप्रदश्चैव आदिव्याधिहरस्तथा अनन्तादित्यवच्चस्य अज्ञानादिहरस्तथा अदृश्यो व्यक्तरूपश्च अरूपो नात्रवत्सलः अमोघशक्तिराश्रितप्रीतश्चाविद्यामूलनाशकः आधारश्चानिकेतश्च आश्रितार्तिप्रभञ्जनः आपन्नात्